तर्हि इदानीं पूर्वं स्वरूपलक्षणं किमस्ति इति उक्त्वा अनन्तरं तटस्थलक्षणं प्रति पुनः। तर्हि ब्रह्मणः स्वरूपलक्षणं किमस्ति इति चेत् सत्यं, ज्ञानम्, अनन्तम्, आनन्दः, एतदेव स्वरूपलक्षणत्वेन, एतत् सर्वं स्वरूपलक्षणत्वेन शास्त्रेषु स्वीक्रियते। तर्हि ब्रह्मणः सत्यमित्युक्ते अबाध्यं, सत्यमित्युक्ते त्रिकालाबाध्यं, कस्मिंश्चिदपि काले यस्य बाधो न भवति तदेव सत्यं। लोकेपि अस्माभिः सत्यम् इति पदस्य प्रयोगः यदा क्रियते, मया सत्यम् उच्यते इति अस्माभिः प्रायः क्रियते खलु, सत्यम् उच्यते। तर्हि सत्यम् उच्यते इत्यस्य कः अर्थः भवति? नाम यत् मया उच्यते तत् अबाधितमस्ति, तत् केनापि प्रमाणेन बाधयितुं न शक्यते इति लौकिकं यत् सत्यत्वमस्ति। अस्माभिः व्यवहारेषु उच्यते खलु, मया सत्यम् उच्यते, तेन असत्यं